हरि ओम्। ॐ नमो भगवते वासुदेवाय। श्रीरुद्र उवाच। जिदं तात्मविद्धुर्यः स्वस्तये स्वस्तिरस्तु मे भवता राधसाराद्धं सर्वस्मा आत्मने नमः। नमः पङ्कजनाभाय भूतसूक्ष्मेन्द्रियात्मने वासुदेवाय शान्ताय कूटस्थाय स्वरोचिषे सङ्कर्षणाय सूक्ष्माय दुरन्तायान्तकाय च नमो विश्वप्रबोधाय प्रद्युम्नायान्तरात्मने। नमो नमो निरुद्धाय ऋषिकेशेन्द्रियात्मने नमः परमहंसाय पूर्णाय निभृतात्मने स्वर्गापवर्गद्वाराय नित्यं शुचिषदे नमः। नमो हिरण्यवीर्याय चातुर्होत्राय तन्दवे। नम ऊर्जयिषे त्रय्याः पदये यज्ञरेतसे तृप्तिदाय च जीवानां नमः सर्वरसात्मने। सर्वसत्त्वात्मदेहाय विशेषाय स्थवीयसे नमस्त्रैलोक्यपालाय सह ओजोबलाय च। अर्थलिङ्गाय नभसे नमोऽन्तर्बहिरात्मने नमः पुण्याय लोकाय अमुष्मयी भूरिवर्चसे। प्रवृत्ताय निवृत्ताय पितृदेवाय कर्मणे नमो धर्मविपाकाय मृत्यवे दुःखदाय च। नमस्त आशिषामीशमनवे कारणात्मने नमो धर्माय बृहदे कृष्णायागुण्ठमेधसे पुरुषाय पुराणाय साङ्ख्ययोगेश्वराय च। शक्तित्रयसमेताय मीढुषेऽहं कृतात्मने चेद आकूतिरूपाय नमो वाजो विभूतये। दर्शनं नो दिदृक्षूणां देहि भागवदार्चितं रूपं प्रियतमं स्वानां सर्वेन्द्रियगुणाञ्जनं। स्निग्धप्रावृड्घनश्यामं सर्वसौन्दर्यसङ्ग्रहं चार्वायतचतुर्बाहुं सुजातरुचिराननं पद्मकोशपलाशाक्षं सुन्दरभ्रूसुनासिकं सुद्दिजं सुकपोलास्यं समकर्णविभूषणम्। प्रीतिप्रहसितावाङ्गमलकैरुपशोभितं लसत्पङ्कजकिञ्जल्कदुकूलं मृष्टकुण्डलं स्फुरत्किरीटवलयहारनूपुरमेखलं शङ्खुचक्रगदा पद्ममालामण्युत्तमर्धिमत। सिंहस्कन्धद्दिशो बिभ्रत्सौभगग्रीवकौस्तुभं श्रियानपायिन्या क्षिप्तनिकषाश्मोरसोल्लसत् पूररेजकसंविघ्नवलिवल्गुदलोदरं प्रतिसङ्क्रामयद्विश्वं नाभ्यावर्तगभीरया। श्यामश्रोण्यधिरोचिष्णुदुकूलस्वर्णमेखलं समचार्वं घ्रिजं घोरुनिम्नजानुसुदर्शनं पदा शरत्पद्मपलाशरोचिषा नखद्युभिन्नोन्दरघं विधुन्नत प्रदर्शयस्सीयमपास्तसाध्वसं पदं गुरो मार्गगुरुस्तमोजुषाम्। एतद्रूपमनुध्येयमात्मशुद्धिमभीप्सतां यद्भक्तियोगोभयदः स्वधर्ममनुतिष्ठतां भवान् भक्तिमदालभ्यो दुर्लभः सर्वदेहिनां स्वाराज्यस्याप्यभिमत एकान्तेनात्मविद्गतिः। तं दुराराध्यमाराध्य सतामपि दुरापया एकान्तभक्त्या को वाञ्छेत् पादमूलं विना बहिः। यत्र निर्विष्टमरणं कृतान्तो नाभिमन्यते विश्वं विध्वंसयन् वीर्यशौर्यविस्फूर्जितभ्रुवा। क्षणेर्धेनाभितुलये न स्वर्गं न पुनर्भवं भगवत्संज्ञसङ्गस्य मर्त्यानां किमुताशिषः। अधानघां घ्रेस्तव कीर्तितीर्थयोरन्तर्बहिः स्नानविधूतपाप्मनां भूतेक्षनुक्रोशसुसत्त्वशीलिनां। स्यात्सङ्गमोऽनुग्रह एष नस्तव। न यस्य चित्तं बहिरर्थविभ्रमं तमो गुहायां च विशुद्धमाविशत्। यद्भक्तियोगानुगृहीतमञ्जसा मुनिर्विज्येष्ठेन नु तत्र ते गतिम्। यत्रेदं व्यज्यते विश्वं विश्वस्मिन्नवभाति यत् तल्त्वं ब्रह्म परं ज्योतिराकाशमिव विस्तृतम्। यो माययेदं पुरुरूपया सृजन् बिभर्ति भूयक्षभयत्यविक्रियः। यद्भेदबुद्धिः सदिवात्मदुस्तया तमात्मतन्त्रं भगवन् प्रतीमहि। क्रियाकलापैरिदमेव योगिनः श्रद्धान्विताः साधु यजन्ति सिद्धये। भूतेन्द्रियान्तःकरणोपलक्षितं वेदे च तन्त्रे च त एव कोविदाः। त्वमेक आद्यः पुरुषः सुप्तशक्तिस्तया रजःसत्तत्त्वतमो विभिद्यते। महानहं खं मरुदग्निवर्धराः सुरर्षयो भूतगणा इदं यदः। सृष्टं स्वशक्तेदमनुप्रविष्टश्चतुर्विधं पुरमात्मांशकेन। अधो विदुस्तं पुरुषं सन्दमन्तर्भुङ्क्ते ऋषिकैर्मधुसारघं यः। स एष लोकानदि चण्डवेगो विकर्षसि त्वं खलु कालयानः। भूतानि भूतैरनुमेयतत्त्वो घनावलीर्वायुरिवाविशः। स एष लोकानदि चण्डवेगो विकर्षसि त्वं खलु कालयानः। भूतानि भूतैरनुमेयतत्त्वो घनावलीर्वायुरिवाविशह्यः। प्रमत्तमुच्चैरिति कृत्य चिन्तया प्रवृद्धलोभं विषयेषु लालसं। त्वमप्रमत्तः सहसाभिपद्यसे क्षुल्लीलिहानो हिरिवाघुमन्तकः। कस्त्वत्पदाब्जं विजहाति पण्डितो यस्तेव मानव्ययमानकेतनः। विशङ्कयास्मद्गुरुरर्चति स्म यद्विनोपपत्तिं मनवश्चतुर्दश। अथ त्वमसि नो ब्रह्मन् परमात्मन् विपश्चितां विश्वं रुद्रपयध्वस्तमकुतश्चिद्भयागतिः। इदं जपदभद्रं वो विशुद्धा नृपनन्दनाः स्वधर्ममनुतिष्ठन्तो भगवत्यर्पिताशयाः। तमेवात्मानमात्मस्थं सर्वभूतेष्वस्थितं पूजयध्वं गृणन्तश्च ध्यायन्तश्चासकृद्धरिं। योगादेशमुपासाद्य धारयन्तो मनुव्रताः समाहितधियः सर्व एतदभ्यः सदा धृताः। इदमाह पुरास्माकं भगवान् विश्वसृक्पतिः भृग्वादीनामात्मजानां सिसृक्षु संसिसृक्षतां। ते वयं नोदिताः सर्वे प्रजासर्गे प्रजेश्वराः। अनेन ध्वस्ततमसः सिसृक्ष्मो विविधाः प्रजाः। अधेदं नित्यदा युक्तो जपन्नवहितः पुमान् अजिराच्छ्रेय आप्नोति वासुदेवपरायणः। श्रेयसामिह सर्वेषां ज्ञानं निःश्रेयसं परं सुखं तरति दुष्पारं ज्ञाननौर्व्यसनार्णवम्। य इमं श्रद्धया युक्तो मद्गीतं भगवत्स्तवम् अधीयानो दुराराध्यं हरिमाराधयत्यसौ। विन्दते पुरुषो मुष्माद्यद्यदिच्छत्य सत्वरं मद्गीतगीतात् सुप्रीतात् श्रेयसामेकवल्लभात्। इदं यः कल्य उत्थाय प्राञ्जलिश्रद्धयान्वितः शृणुयाच्छ्रावयेन्मर्त्यो मुच्यते कर्मबन्धनैः। गीतं मयेदं नरदेवनन्दनाः परस्य पुंसः परमात्मनस्तव। जपन्त एकाग्रधियस्तपो महच्चरध्वमन्दे तद आप्स्यधेप्सितम्। हरि ओं तत्सत्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे रुद्रगीतं नाम चतुर्विंशतितमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं। गोविन्द गोविन्द। श्रीहरये नमः।